श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ पञ्चमोऽध्यायः ஐந்தாவது அத்தியாயம் விதுரர் கேட்க மைத்ரேயர் படைப்பை பற்றி வர்ணித்தல். ஸ்ரீ சுக உவாச்ச வாரித்யுனத்யா ரிஷபः குரூணாம் மைத்ரேயமாசீனமகாதபோதம் ஷத்தோபஸ்ருத்யாच्युतभावशुद्धः पप्रच्छ सौशील्यगुणाभितृप्तः. विदुर उवाच सुखाय कर्मणि करोति लोको न तैः सुखं वान्यत् उपारमं वा विन्देत भूयस्तत एव दुःखं यदत्र युक्तं भगवान् वदेन्नः. जनस्य कृष्णात् विमुखस्य दैवात् अधर्मशीलस्य सुदुःखितस्य अनुग्रहायेह चरन्ति नूनं भूतानि भव्यानि जनार्दनस्य. तत्साधुवर्यादिशवत्मशम्नः सम्राधितो भगवान् येन पुंसां हृदि स्थितो यच्छति भक्तिपूते ज्ञानं सतत्वादिगमं पुराणं करोति कर्माणि कृतावतारो यान्यात्मतन्त्रो भगवान् स्त्रियधीशः यथा ससर्जाग्र इदं निरीहः संस्थाप्य वृत्तिं जगतो विधत्ते यथा पुनस्वेख इदं निवेश्य शेते गुहायां स निवृत्तवृत्तिः योगेश्वराधीश्वर एक एतद् अनुप्रविष्टो बहुधा यथासीत् क्रीडन् विधत्ते द्विजगोऽसुराणां क्षेमाय कर्माण्यवतारभेदैः मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौलेश्चरितामृतानि यैस्तत्त्वभेदैरधिलोकनाथो लोकान् सकलोकपालान् अचीक्लुबद्यत्र हि सर्वसत्त्व निगाय भेदोऽधिकृतः प्रतीतः. येन प्रजानामुत आत्मकर्म रूपाभिधानां च भितां व्यधत्त नारायणो विश्वसुडात्मयोनिः एतच्च नो वर्णय विप्रवर्य. परावरेषां भगवन्व्रतानि श्रुतानि मे व्यासमुखात् भीक्ष्णम् अतृप्नुमक्षुल्लसुखावहानां तेषामृते कृष्णकथामृतौघात् कस्तृप्नुयात्तीर्थपदोऽपि दानात् सत्रेषु वत्सूरिभिरीड्यमानात् यः कर्णनाढ्यं पुरुषस्य यातो भवप्रदां गेहरतिं चिनत्ति. मुनिर्विवक्षुर्भगवद्गुणानां सखापि ते भारतमाह कृष्णः यस्मिन् नृणां घ्राम्यसुखानुवादैः मतिर्गृहीतानुहरे कथायां सा श्रद्धधानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः हरेः पदानुस्मृतिनिर्वृतस्य समस्तदुःखात्ययमाशु दत्ते. ताञ्चोच्य शोच्यानविदोऽनुशोचे हरे कथायां विमुखानगेन क्षिणोति देवो निमिषस्तु येषाम् आयुर्वृथावादकदिं स्मृतीनां. तदस्य कौशारवशर्मदाधुर्
हरे कथामेव कथासु सारम् उद्धृत्य पुष्पेभ्य इवार्तबन्धो शिवाय नः कीर्तयतीर्थकीर्तेः स विश्वजन्मस्थितिसंयमार्थे कृतावतारः प्रगृहीतशक्तिः चकार कर्माण्यतिपूरुषाणि यानीश्वरः कीर्तयतानि मह्यम्। श्रीशुक उवाच स एवं भगवान् पृष्टः क्षत्राकौशारविर्मुनिः पुंसां निःश्रेयसार्थेन तमाह बहुमानयन्। मैत्रेय उवाच साधु पृष्टं त्वया साधु लोकान् साध्वनुगृह्णता कीर्तिं वितन्वता लोके आत्मनो धोक्षजात्मनः नैतच्चित्रं त्वयि क्षक्तः पादरायणवीर्यजे गृहीतोऽनन्यभावेन यत्त्वया हरिरीश्वरः माण्डव्यशापाद्भगवान् प्रजासंयमनो यमः भ्रातुक्षेत्रे भुजिष्यायां जातः सत्यवती सुतात् भवान् भगवतो नित्यं सम्मतः सानुगस्य च यस्य ज्ञानोपदेशाय मादिशद्भगवान् व्रजन् अत ते भगवल्लीला योगमायोपबृंहिताः विश्वस्थित्युद्भवान्तार्था वर्णयाम्यनुपूर्वशः भगवानेकासेदम् अग्र आत्मात्मनां विभुः आत्मेच्छानुगतावात्मा नानामत्युपलक्षणः स वा एष तदा द्रष्टा नापश्यदृश्यमेकराट् मेने सन्तमिवात्मानं सुप्तशक्तिरसुप्तदृक् स वा एतस्य संद्रष्टुः शक्तिः सदसदात्मिका माया नाम महाभाग ययेदं निर्ममे विभुः कालवृत्त्या तु मायायां गुणमय्याम् अधोक्षजः पुरुषेणात्मभूतेन वीर्यमाधत्त वीर्यवान् तथो भवन्महत्तत्त्वम् अव्यक्तात् कालचोदितात् विज्ञानात्मात्मदेहस्थं विश्वं व्यञ्जनस्तमोऽनुतः सोऽप्यंशगुणकालात्मा भगवद्दृष्टिगोचरः आत्मानं व्यकरोदात्मा विश्वस्यास्य सिसृक्षया महत्तत्त्वाद्विकुर्वाणात् अहं तत्त्वं व्यजायत कार्यकारणकर्त्रात्मा भूतेन्द्रियमनोमयः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिधा अहं तत्त्वाद्विकुर्वाणान् मनोवैकारिकादभूत् वैकारिकाश्च ये देवा अत्ताभिव्यञ्जनं यथः तैजसानीन्द्रियाण्येव ज्ञानकर्ममयानि च तामसो भूतसूक्ष्माधीर्यतः कं लिङ्गमात्मनः कालमायांशयोगेन भगवद्वीक्षितं नभः नभस्सोऽनुसृतं स्पर्शं विकुर्वन्निर्ममे निलं
अनिलोऽपि विकुर्वाणो नभसोरुपलान्वितः सर्जरूपतन्मात्रं ज्योतिर्लोकस्य लोचनम् अनिलेनान्वितं ज्योतिर्विकुर्वत्परवीक्षितम् आदत्ताम्भोरसमयं कालमायांशयो गतः ज्योतिषाम्भोनुसंसृष्टं विकुर्वद्ब्रह्मवीक्षितं महीं गन्धगुणामादात् कालमायांशयो गतः भूतानां नम आदीनां यद्यद्भव्यावरावरं तेषां परानुसंसर्गात् यथा सांख्यं गुणान् विदुः एते देवाः कला विष्णोः कालमायांशलिङ्गिनः नानात्वात् स्वक्रियानीशाः प्रोचुः प्राञ्जलयो विभुम् देवा ऊचुः नमामते देवपदारविन्दं प्रपन्नतापोपशमातपत्रं यन्मूलकेतायतयोञ्जसोरो संसारदुःखं बहिरुत्क्षिपन्ति दातर्यदस्मिन् भव ईश जीवास्तापत्रयेनोपहता न शर्म आत्मल्लभन्ते भगवंस्तवाङ्घ्रिच्छायां सविद्यामत आश्रयेम मार्गन्ति यत्ते मुखपद्मनीडैश्चन्दस्सुपर्णैरुषयो विविक्ते यस्यागमर्षोदसरिद्वरायाः पदं पदं तीर्थपदः प्रपन्नाः यश्रद्धया श्रुतवत्या च भक्त्या संमृज्यमाने हृदये वधाय ज्ञानेन वैराग्यबलेन धीरा रजेम तत्तेऽङ्घ्रिसरोजपीडम् विश्वस्य जन्मस्थितिसंयमार्थे कृतावतारस्य पदाम्बुजं ते रजेम सर्वे शरणं यदीश स्मृतं प्रयच्छत्यभयं स्वपुंसां यत्सानुबन्धे सति देहगेहे ममाहमित्यूढदुराग्रहाणां पुंसां सुदूरं वसतोऽपि पुर्यां भजेम तत्ते भगवन्पदाब्जं तान्वैह्यसत्वृत्तिभिरक्षिभिर्ये पराहृदान्तर्मनसः परेश अतो न पश्यन्त्युरुगाय नूनम् एते पदन्यासविलासलक्ष्म्याः पानेन ते देवकथासुधायाः प्रवृद्धभक्त्या विशदाशया ये वैराग्यसारं प्रतिलभ्य बोधं यदाञ्जसान्वीयुरकुण्ठधिष्ण्यं तथा परे चात्मसमाधियोगबलेन जित्वा प्रकृतिं बलिष्ठां त्वामेव धीराः पुरुषं विशन्ति तेषां श्रमस्यान्न सेवया ते तत्ते वयं लोकसिसृक्षयाद्य त्वयानुसृष्टा स्त्रिभिरात्मभिः स्म सर्वे वियुक्ता स्वविहारतन्त्रं न शक्नुमस्तत्प्रतिहर्तवे ते यावद्बलिं तेजहरामकाले यथा वयं चान्नमदाम यत्र यतो भयेषां त इमे हि लोकाः बलिं हरन्तोऽन्न मदन्त्यनूहाः त्वं नः सुराणामसि सान्वयानां कूटस्थ आद्यः पुरुषः पुराणः त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेजः
ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते त्वं न स्वचक्षुः परिदेहि शक्त्या देवक्रियार्ते यदनुग्रहाणाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे पञ्चमोऽध्यायः। हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।